ేతమాలభేదూతికామ వాయుర్వైక్షేపిష్టా దేవతామాజిమేవస్వేన భాగభేదేనోపధావతి సదేవైనం భూతింగమయతి భవత్యేవాదిక్షిప్రా దేవతేత్యాహుస్వైనమీశ్వరా ప్రదహయత్యేతమేవ సంతం వాయవే నిజత్వత ఆలభేతయద్వా అస్యధితిర్ధృతయేవ భూరిమువైత్యప్రదాహాయ భవత్యేవ వాయవే నిజత్వత ఆలభేత గ్రామకామో వాయుర్వాజిమా ప్రజానస్యోతానే నీయతే వాయుమేవ నిజత్వం దగ్గస్వేన భాగధేయేనోపధావతి సదేవాస్మై ప్రజానస్యోతాని యచ్చతి గ్రామ్యేవ భవతి నియుత్వదే భవతి ధ్రువాదేవాస్మా అనవగాః కరోతి వాయవే నియుత్వత ఆలభేద ప్రజాకామః ప్రాణో వై వాయురపానో నియుత్ప్రాణాపానో ఖలు వాదే తస్య ప్రజాయా అపక్రామతో జోనం ప్రజాదేశం ప్రజాన్న విందదే వాయుమేవ నియుత్వం దగ్గస్వేన భాగధేయేనోపధావతి సదేవాస్మై ప్రాణాపానాభ్యాం ప్రజాం ప్రజనయతి విందదే ప్రజాం వాయవే నియుత్వత ఆలభేదజ్యోగామయావే ప్రాణో వై వాయురపానో నియుత్ప్రాణాపానో ఖలు వాదే తస్మాదపక్రామతో యస్య జ్యోగామయతి వాయుమేవ నియుత్వం దగ్గస్వేన భాగధేయేనోపధావతి సదేవాస్మిన్ ప్రాణాపానో తథాత్యుతయదీతా సర్భవతి జీవత్యేవ ప్రజాపతిర్వాజిదమేక ఆసీత్ సోకామగత ప్రజా పశూన్ సృజయతేతి స ఆత్మనో వపాముదక్ష్య దత్తామగ్నో ప్రాగృహ్ణాత్తతోజస్తో పరః సమభవత్తగ్స్వాజై దేవతాజా ఆలభత తతో వై సత్ ప్రజా పశూన సృజతజః ప్రజా కామః పశుకామ స్యాత్ సజేతం రాజాపత్యమజంతో పరమాలభేద ప్రజాపతిమేవ స్వేన భాగధేదేనోపధావతి సదేవాస్మై ప్రజాం పశూన్ ప్రజనయతి యచ్మ శృణస్తత్పురుషాణాగం రూపం యత్తో పరస్తరశ్వానాయ్యదన్యతో తం తద్గవాయ్యదవిజాయవ సభాస్తదవేనాయ్యదజస్తదజానామేతావంతో వై గ్రామ్యాః పశవస్తాన్ రూపేణైవావరుంధే సోమా పౌష్మం త్రైతమాలభేద పశుకామద్వౌ వా అజాదే స్తనౌ నానైవ ద్వాభిజాయతే ఊర్జం పుష్టిం త్రిదేలః సోమా పోషణావేవ స్వేన భాగధేదేనోపధావతి తావేవాస్మై పశూన్ ప్రజనయతః సోమో వైరేదోధాః పూషా పశూనాం ప్రజనయత సోమదేవాస్మై రేదో దధాతి పూషా పశూన్ ప్రజనగత్యౌదుంబరోజూపో భవత్యోర్ద్వాదుంబరవోర్గ్వసవోర్జైవాస్మావోర్జం పశూనవరుంధే ప్రజాపతిః ప్రజా అసృజత అస్మాత్ సృష్టాః పరాజేరాయంతా వరుణమగచ్చంతా అన్వయేత్తాః పునరయాచత అస్మై న పునరదదాత్ స్వాబ్రవీద్వరం రణేష్వాచ మే పునర్దేహేది తాసాం వరమాలభత స కృష్ణరేకశితి పాద భవంజో వరుణ గృహీత స్యాత్ సజేతం వరుణం కృష్ణమేకశితి పాదమాలభేద వరుణమేవ స్వేన భాగధేయేనోపధావతి సదేవై వరుణ భాషాన్ముంచతి కృష్ణరేకశితి పాద్భవతి వారుణోర్గేషదేవదజా సమృద్ధై సువర్ధానురాసురస్సూర్యం తమసా విద్ధత్తస్మై దేవాః ప్రాజశ్చిత్యమైచ్ఛంతః స యత్ర సమంతమోపాఘ్నం సా కృష్ణా విరభవద్యద్విదేదగుం సా ఫల్గుణీ యత్రిదేదగుం సా బలక్షేదధ్యస్థాదపాక్రందన్ సా విర్వశా సమభవత్తే దేవా అబ్రువం దేవ పశుర్ అజగం సమభూత్ కస్మాది మమాలప్స్యామః యత్త సవేదర్హ్యల్పా పృథివ్యాసేత జాతావోషధజస్తామబింబసామాదిత్యేభ్యః కామాయాలభంత తతో వా అప్రసద పృథివ్యజాగంతౌషధజోజః కామయేత ప్రథేన పశుభిః ప్రప్రజజా జాయేతేతి సదేతామబింబసామాదిత్యేభ్యః కామాయాలభేతాదిత్యానేవ కాలగ్స్వేన భాగధేదేనోపధావతి తయేవైనం ప్రచయన్
देशभ्यः प्रजया जनयन् दशावादित्यो नर्यरोच तदस्मै देवाः प्राजश्चित्यमैच्छन्तस्मादेतामनः आलभन्ताग्नेरेङ्कृष्णग्रेवेगुं सगं हिदामयेन्द्रेगस्वेदाम्बारहस्पत्यान्ताभिरेवास्मिन्दुसमदधर्यों ब्रह्मवर्चसकामस्यात्तस्मादेतामनः आलभेदाग्नेरेङ्कृष्णग्रेवेगं सगं हिदामयेन्द्रेगस्वेताम्बारहस्पत्या भेदा एव देवता स्वेन भागधेयेनोपधापदिता एवास्मिन् ब्रह्मवर्चसं दधति ब्रह्मवर्चस्येव भवति वसन्ता प्रातराग्नेयेन् कृष्णग्रेवेमालभेदग्रेष्मे मध्यन्तने सगं हिदामयेन्द्रेगं शरद्यपराह्ने श्वेताम्बारहस्पत्यान्द्रेणि वा आदित्यस्य तेजागुंसि वसन्ता प्रातर्ग्रेष्मे मध्यन्दिने शरद्यपराह्नेजापं देवतेजागुंसितान्येवावरुन्धे संवत्सरं पर्यालभ्यन्ते संवत्सरो मयि ब्रह्मवर्चसस्य प्रदाता संवत्सर देवास्मै ब्रह्मवर्चसं प्रयच्छति ब्रह्मवर्चस्येव भवति गर्भिणजो भवन्तेन्द्रियं वै गर्भयन्द्रियमेवास्मिन् दधति सारस्वतीं मेरेमालभेदेश्वरो वाचोपतितोः संवाचन्नपदे द्वाग्वैरस्पदे सरस्वतीमेव स्वेन भागधेनोपधावति सैवास्मिन् वाचं दधाति प्रवदिता वाचो भवत्यपन्नदति भवति तस्मान्मनुष्याः सर्वां वाचं वदन्त्याग्नेदं कृष्णग्रेवमालभेद सौम्यं बभ्रं ज्योगामया व्यग्निं वादेतस्य शरीरं गच्छति सोमगुं रसोऽस्य ज्योगामयत्यग्नेरेवास्य शरीरन्निश्रेणादि सोमाद्यसमुदयदीदासुर्भवदजेवत्येव सौम्यं बभ्रमालभेदाग्नेदं कृष्णग्रेवं व्रजागामः सोमो वैरेतोधाग्न्यः प्रजानाहं व्रजनयिता सोमदेवास्मैरेतो दधात्यग्न्यः प्रजां व्रजनयति विन्दते प्रजामाहाग्नेदं कृष्णग्रेवमालभेद सौम्यं बभ्रियो ब्राह्मणो विद्यामनोच्चन विरोचेदयदाग्नेदो भवति तेजदेवास्मिन् तेन दधादयत् सौम्यो ब्रह्मवर्चसं तेन कृष्णग्रेव आग्नेदो भवति तमयेवास्मादपहन्ति श्वेतो भवति ऋषमेवास्मिन् दधाति बभ्रः सौम्यो भवति ब्रह्मवर्चसमेवास्मिन् कृषिं दधात्याग्नेदं कृष्णग्रेवमालभेद सौम्यं बभ्रुमाग्नेदं कृष्णग्रेवं विस्पर्धमानाग्नेदो वै ब्राह्मणः सौम्यो राजन्याभिदः सौम्यमाग्नेदो भवदस्तेजसैव ब्रह्मण भगतो राष्ट्रं परिगृह्णात्य कथा समावृन्दे पुरजेनं दधते देवासुरा एषु लोकेष्व स्पर्धन्त सरेतं विष्णुर्वामनमपश्यत्तग्स्मादे देवताया आलभत ततो वै सदिमान् लोकानभ्यजगद्वैष्णवं वामनमालभेद स्पर्धमानो विष्णुरेव भूत्वेमान् लोकानभ्यजगति विषम आलभेद विषमानि महिमे लोकाः समृद्ध्या इन्द्राय मन्यमदे मनस्वदे ललामं राशृङ्गमालभेद सङ्ग्रामे संयत्त इन्द्रजेण वै मन्युना मनसा सङ्ग्रामं जगतेन्द्रमेव मन्युमन्तं मनस्वन्तज्ञस्वेन भागधेदेनोपधापदि स एवास्मिन्निन्द्रियं मन्यं मनो दधाति जगदिदगं सङ्ग्रामिन्द्राय मरुत्वदे विष्णुसच्छमालभेदग्रामकामगिन्द्रमेव मरुत्वं तज्ञस्वेन भागधेदेनोपधापदि स एवास्मै स जातान् प्रगच्छति ग्राम्येव भवति दृढभस्तेनैन्द्रो यत्प्रश्नस्तेन मारुतस्समृद्धि पश्चात् कृष्णसख्यो भवति पश्चादन्नवसागिनेमेवास्मै विशङ्करोति सौम्यं भेदान्न कामः सौम्यं वा अन्नगुं सोममेव स्वेन भागभेदेनोपधापति सेवास्मा अन्नं प्रयच्छत्यन्नादेव भवति बभ्रुर्भवत्येतद्वान्नस्य रूपकं समृद्धे सौम्यं बभ्रमालभेदयमलगो राज्यागसन्तगो राज्यन्नोपनमेत्सौम्य
सौम्यम् वैराज्यम् सोममेवस्येन भागधे देनोपधापति सदेवास्मि राज्यम् प्रयच्छत्युपैनगम् राज्यम् नमति बभ्रुर्भवत्येतम् मे सोमश्च रूपकम् समृद्धा इन्द्राय वृत्रधुरेण रामम् राशृङ्गमानभेदगतश्रेः प्रतिष्ठा कामः पाप्मानमेव वृत्रम् तीर्त्वा प्रतिष्ठाम् गच्छतेन्द्राराभिमादिघ्ने ललामम् प्राशृङ्गमानभेदजः पाप्मना गृहे तस्यात् पाप्मा वा अभिमादिरिन्द्रमेवाभिमादिहनज्ञश्चेन भागभेदेनोपधापति सदेवास्मात् पाप्मानमधिमादिम् प्रणुदत इन्द्राय वज्रणे ललामम् प्राशृङ्गमानभेदजमलगुम् राज्यादसन्दगुम् राज्यम् नोपनमेदिन्द्रमेव वज्रणज्ञस्वेन भागभेदेनोपधापति सदेवास्मे वज्रम् प्रगच्छति सदेनम् वज्रो भोज्यागन्ध उपैनगम् राज्यम् नमति ललामः प्राशृङ्गो भवत्येतद्वै वज्रस्य रूपकम् समृद्ध्यै असावादित्यो न व्यरोचत तस्मै देवाः प्रायश्चित्यमेच्छन्तस्मादेतान् दशर्षभामालभन्दन दैवास्मिन् द्विषमदधुर्यो ब्रह्मवर्चस कामः स्यात् तस्मादेतान् दशर्षभामालभेदामुमेवादित्यज्ञस्वेन स देवास्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चस्येव भवति वसन्ताः प्रातस्त्रेण लामानालभेद ग्रीष्मे मध्यन्ते नेत्रेच्छति पृष्ठान् शरद्यपराह्नेत्रेच्छति वारान्त्रेणि वा आदित्यस्त तेजागुंसि वसन्ताः प्रातर्ग्रीष्मे मध्यन्ते ने शरद्यपराह्ने जावन्तेव तेजागुंसि तान्ये वा वरुन्धे आलभ्यन्ते पूर्वमेवास्मिन् तेजो दधाति संवत्सरम् वर्यालभ्यन्ते संवत्सरो वै ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मै ये ब्रह्मवर्चसं प्रयच्छति ब्रह्मवर्चस्येव भवति संवत्सरस्य परस्तात् प्राजापत्यम् कद्युमालभेद प्रजापतिः सर्वा देवता देवताः स्वेव प्रतिष्ठति गति विधेयात् दुश्चर्मा भविष्यामि सोमापौष्णज्ञश्याममानभेद सौम्यो वै देवतजा पुरुषः पौष्णाः पशवस्वजैवास्मै देवतजा पशुभिस्त्वजङ्गरोदि न दुश्चर्मा भवति देवाश्च वै नमश्चास्मिन् लोके स्पर्धन्तस यमो देवानामिन्द्रियम् वीर्यमजुपत तद्यमश्च यमत्वन्ते देवा अमन्यन्त यमो वारिदमभोज्यद्वजज्ञस्मगजते प्रजापतिमुपाधाव सजेतौ प्रजापतिरात्मनवृक्षवसौ निरमिमेदते देवावेष्णावरुणेम् वशामालभन्तैन्द्रमुक्षाणम् त्वम् वरुणेनैव ग्राहयित्वा विष्णुना यज्ञेन प्राणतन्त्रैन्द्रेणैवास्येहेन्द्रियमवृन्ततजोऽभ्यादृजवान् स्यात् सस्पर्धमानो वेष्णावरुणेम् वशामालभेतैन्द्रमुक्षाणम् वरुणेनैवभ्यादृजम् ग्राहयित्वा विष्णुना यज्ञेन प्रणुदत ऐन्द्रेणैवास्येन्द्रियम् वृन्दे भवत्यात्मना परास्यभ्यादुर्जा भवतेन्द्र वृत्रमहन्तम् वृत्र हतश्रानशभिर्भोगेरसिनात्तस्य वृत्रस्य शेरषतो गाभबुदायम् दावैदेह्यो भवन्ता सा मृगभोजघनेन दयित्तमिन्द्राचारत्सो मन्यतजो वारिपमालभेदमुच्छेदास्मात् पाप्मनगिति स आग्नेयम् कृष्णग्रेपमालभतैन्द्रमृढभन्तस्याग्निरेवस्येनोपसृतशोडसथा वृत्रस्य भोगानप्यदह दैन्द्रेणेत्मन्नधत्तजः पाप्मना गृहे तस्यात् स आग्नेयम् कृष्णग्रेपमालभेदैन्द्रमृषभमग्निरेवास्य स्वेन भागभेदेनोपसृतः पाप्मानमविदहत्यैन्द्रेणेन्द्रियमात्मन् धत्ते मुच्यते पाप्मनोभवत्येव पृथिव्याम् चेतमालभेदज्योगपरध्वन
ृथिवीस्ेनोपधापतिनम प्रतिष्ठांगमयत प्रत्यपतिषति पर्यारिणी भवति पर्यारीगपरुद्ध समृद्धेवाजम भत्सानभेद बाजुर्वा अनजोत्सिमेवास्म लोक अपशुष्का विडपशुष्काथैषज्योगपरुद्ध वायुमेव स्वेन भागधे जैनोपधापति सदेवास्मादिमाल्लोकानि सम्प्रजापयति प्रास्मादिमे लोकास्तमन्त्रिभुञ्जत्येनम् विडुपतिष्ठते इन्द्रो बलस्य विलमपौर्णोत्सरमुत्तमः पशुदासेत्तम् पृष्ठम् प्रति सङ्गृह्यो दक्षिदत्तगुम् सहस्रम् पशवो नोदायन् समुन्नतो भवद्यः पशुकामस्यान्द्रमुन्नतमालभेदेन्द्रमेव स्वेन भागधेनोपधापति सदेवास्मे पशून् प्रगच्छति पशुमानेव भवत्युन्नतो भवति साहस्रे वारेषा लक्ष्मीदुन्नतो लक्ष्मीदेव पशोनवरुम् यदा सहस्रम् पशोन् प्राहनुजानसवैष्णवम् वा मनमालभेदैतस्मिन् वैरत्सहस्रमध्यतिष्ठत्तस्मादेश वा मनः समेषितः पशुभ्यदेव प्रजातेभ्यः प्रतिष्ठान्नधाति गोरहति सहस्रम् पशोन् प्राप्तुमित्याहुरहो रात्राण्येव सहस्रकम् सम्पाद्यालभेद पशवो वा अहोरात्राणि पशोनेव प्रजातान् प्रतिष्ठाङ्गमदद्योषधेभ्यो वेहनमालभेद प्रजागामवोषधजो वादेतम् प्रजादे परिबाधन्ते जोदम् प्रजादे सन् प्रजान्न विन्दतमोषधजः खलु वादेतस्य सोतुमपि घ्नन्ति जा वेहद्भवत्योषधीरेव स्वेन भागते जेनोपधापयुता एवास्मै स्वाद्यो नेः प्रजाम् प्रजनयन्ति इन्द्रदे प्रजामापो वावोषधजो सत्पुरुष आपदेवास्मा असतः सद्यनति तस्मादाहुर्यश्चैवम् वेदयश्च नापस्त्वा वासतः सद्दजतेन्द्रेकम् सोदपशामालभेदभोजिकामो जातो वा रेषजोलम् भोद्वे सम्भोजन्न प्राप्नोतेन्द्रम् खलु वादेशासोत्पापशा भवदिन्द्रमेव स्वेन भागधेदनोपधावति सदेवैनम् भोजिङ्गमयति भवद्येव जगम् सोत्पापशा स्यात्तमैन्द्रमेवालभेदैतद्वापदिन्द्र साक्षादेवेन्द्रियमवरुन्ध ऐन्द्राज्ञम् पुनरुत्सृष्टमानभेदयात्पुरुषात् सोमन्नपि वेद्विच्छिन्नो वादेतस्य सोमपीठो यो ब्राह्मणः सन्नातृतेजात्पुरुषात् सोमन्नपि पतेन्द्राग्ने एव स्वेन भागधेनोपधापदयामेवास्मे सोमपीठम् प्रयच्छत उपैनकम् सोमपीठो नम जगदेन्द्र भवदेन्द्र वै सोमपीठयन्द्रियमेव सोमपीठमवरुन्धे ददाहाग्नेजो भवत्याग्नेजो वैब्राह्मण स्वामेव देवतामनुसन्तनोति पुनरुत्सृष्ट भवति पुनरुत्सृष्टरि बह्ये तस्य सोमपीठः समृद्धे ब्राह्मणस्पत्यन्तो परमानभेदाभिचरम् ब्रह्मणस्पतिमेव स्वेन भागभेदेनोपधावति तस्मादेवैनमावृष्टति ताजगात्रिमार्च्छदतो परो भवति क्षुरपविर्वारेषा लक्ष्मी यत्तो परः समृद्ध्यैश्चो योपो भवति वज्रो वैश्चो वज्रमेवास्मै प्रहरति शरमयम् बलिः शृणात्येवैनम् वैभेदय विद्मोऽभिनत्येवैनम् बृहस्पत्यकंशत पृष्ठमालभेद ग्रामकामोजः कामजेन पृष्ठकम् समानानागस्यामिज बृहस्पतिमेव स्वेन भागधेदेनोपधापति सदेवैनम् पृष्ठकम् समानानाहाङ्गरो निग्राम्ये भवति शिलपृष्ठो भवति बालहस्पत्योत्येन देवदा समृद्धे पोष्णग्यश्याममालभेदान्न कामोन्नम् वै भूषाणमेव स्वेन भागधेदेनोपधापति सदेवा अन्नम् प्रगच्छत्यन्नादेव श्यामो भवत्येतम् वा अन्नस्य रूपकम् समृद्धे मारुतम् वृष्णिमालभेदान्न कामान्नम् वै मरुतो मरुतदेव स्वेन भागधेदेनोपधावति तदेवास्मा अन्नम् प्रयच्छन्त्यन्नादेव भवति वृष्णिर्भवत्येतद्वा अन्नस्य रूपकम् समृद्ध्या ऐन्द्रमरुणमालभेदेन्द्रियकामयिन्द्रमेव स्वेन भागधेदेनोपधावति सदे
देवास्मिन्निन्द्रियम् दधातीन्द्रियाव्येव भवद्वरुणो भ्रूमान् भवत्येतद्वामिन्द्रस्य रूपविं समृद्धे सावित्रमुपद्धस्तमालभेदसनिकामस्य पिता वै प्रसवानामीशेषविदानमेव भागभेदेनोपधापदि स देवास्मै सनिम् वसुपति दानकामास्मै प्रजा भवन्ति बद्धस्तो भवति सावित्रोत्येष देवतया समृद्धे वैश्वदेवम् बहुलोपमानभेदान्नकामो वैश्वदेवम् वा अन्नम् विश्वानेव देवान् स्वेन भागभेदेनोपधापदि स देवास्मा अन्नम् प्रयच्छन्तन्नादेव भवति बहुलोपो भवति बहुलोपगृह्यन्नगम् समृद्धे वैश्वदेवम् बहुलोपमानभेदग्रामकामो वैश्वदेवा वैश्वजाता विश्वानेव देवान् स्वेन भागधेनोपधापदिपदेवास्मै स जातान् प्रयच्छन्ति ग्राम्येव भवति बहुलोपो भवति बहुदेवत्यो ह्येष समृद्धे प्राजाभक्यन्तो परमालभेदजस्यानाः ज्ञातमि भज्यो गामजे प्राजाभक्त्यो वै पुरुषः प्रजापदे खलु वैदस्य वेदजस्यानाः ज्ञातमि भज्यो गामयदि प्रजापतिमेव स्वेन भागधेनोपधावैनम् तस्मात् सामान्मुञ्चलितो परो भवति प्राजाभक्त्यो ह्येष देवतया समृद्धे महत्कारो वेगायत्रिगे शिरोच्छनत्तस्यैरसः परापदत्तम् बृहस्पतिरुपागृह्णाच्छाशिरपृष्ठापशा भवद्यो त्रिदेदः परापदत्तम् मित्रावरुणापुपागृह्णेदागुंसाद्विरूपावशा भवद्यस्त्रिदेजः परापदत्तम् विश्वे देवा उपागृह्णन् सा बहुरूपावशा भवद्यश्चतुर्थः परापदत् पृथिवीम् प्राविशत्तम् बृहस्पतिरभ्यगृह्णादस्त्वेवायम् भोगायेति सवक्षवशः समुभवद्यल्लोहिनम् पदापतत्तद्रुद्र उपागृह्णात् सा रौद्रे रोहिणे वशा भवन् बृहस्पत्यागम् सज पृष्ठामालभेद ब्रह्मवर्त सकामो बृहस्पतिमेवस्येन भागभेदेनोपधावति स एवास्मिन् ब्रह्मवर्त सन्दधाति ब्रह्मवर्तस्येव भवति छन्दसाम् वादेशरसा यद्वशारसेव खलु वै ब्रह्मवर्चसम् छन्दसामेव रसेन रसम् ब्रह्मवर्च समवरुन्धे मैत्रावरुणेन्द्रोपामालभेदवृष्टिकामो मैत्रम् वा अहर्वारुणे रात्रिरहोरात्राभ्याम् खलु वै पर्जन्यो वर्षति मित्रावरुणावेव स्वेन भागभेदेनोपधावति तावेवास्मा अहोरात्राभ्याम् पर्जन्यम् वर्षयतश्छन्दसाम् वा देशरसो यद्वशारसरव खलु वै वृष्टिश्छन्दसामेव रसेन रसम् वृष्टिमवरुन्धे मैत्रावरुणेन्द्रिरूपामालभेद प्रजाकामो मैत्रम् वा अहर्वारुणे रात्रिणहोरात्राभ्याम् खलु वै प्रजाः प्रजायन्ते मित्रावरुणावेव स्वेन भागधेनोपधावदितावेवास्मा अहोरात्राभ्याम् प्रजाम् प्रजनयतश्छन्दसाम् वा जेषरसो यद्वशारसरिव खलु वै प्रजाछन्दसामेव रसेन रसम् प्रजामवरुन्धे वैश्वदेवे बहुरूपामानभेदान्नकामो वैश्वदेवम् वा अन्नम् विश्वानेव देवान् स्वेन भागधेनोपधावदितयेवास्मा अन्नम् प्रयच्छन्त्यन्नादेव भवति छन्दसाम् वा जेषरसोऽयद्वशारसदेव खलु वा अन्नम् छन्दसामेव रसेन रसमन्नमवरुन्धे वैश्वदेवीम् बहुरूपामालभेदग्रामकामो वैश्वदेवा वैश्वजाता विश्वानेव देवान् स्वेन भागधेदे नोपधावति तदेवास्मै स जातान् प्रयच्छन्ति ग्राम्येव भवति छन्दसाम् वाजेधरसो यद्वशारसदिव खलु वै स जाताश्छन्दसामेव रसेन रसगौ स जातानवरुन्धे बृहस्पत्यमुक्षवशमानभेद ब्रह्मवर्चस कामो बृहस्पतिमेव स्वेन भागधेदे नोपधावति स देवास्मिन् ब्रह्मवर्चसम् दधाति ब्रह्मवर्चस्येव भवति वशम् वादेश जलदिगदुःखावशय
खलु वै ब्रह्मवर्चसं वशनेव वशं ब्रह्मवर्चसमवरुन्धे रौद्रेणो रोहिणी बालभेदाभिचरन् रुद्रमेव स्वेन भागधेनोपधापति तस्मादेवै नमावृष्टति राजगात्रिमार्च्छति रोहिणी भवति रौद्रे ज्येष्ठा देवतजा समृद्धेश्चो भवति वज्र वैश्यो वज्रमेवास्मै प्रहरति शर्मयम् वरिः शृणात्येवैनम् मेभिजगलिद्भोभिनद्येवैनम् असावादित्योऽनम् यरोचन तस्मै देवाः प्राजश्चित्यमेच्छन्तस्मादेवागिम् सौरे श्वेताम् वशामालभन्दत दैवास्मिन्नुचमदधर्जो ब्रह्मवर्चस कामस्यात्तस्मादेतागम् सौरे श्वेताम् वशामालभेदामुमेवादित्यग्रश्वेन भागधेनोपधावदश देवास्मिन् ब्रह्मवर्चसम् दधाति ब्रह्मवर्चस्येव भवति भैरवो योपो भवत्यसौ आदित्यो यतो जागर ततो बिल्बपुदतिष्ठत्सयोन्नेव ब्रह्मवर्चसमवरुन्धे ब्राह्मणस्पद्याम् बभ्रकर्मे मालभेदाभिचरन् वारुणम् दशकपालम् पुरस्तान्नर्वभेद्वरुणेनैव भ्यादृजङ्ग्राहयित्वा ब्रह्मणा शृणुते बभ्रकर्णे भवद्धे तद्मे ब्रह्मण रूपणम् समेच्छेश्वलोप भवति वज्रो वैश्व वज्रमेवास्मे प्रहरति ैनम् वैष्णवम् वामनवानुभेदयज्ञानोपनमे विष्णुरुभे यज्ञो विष्णुमेवस्तेन भागभेदेनोपधावति स देवास्मै यज्ञम् प्रगच्छत्युपेनै यज्ञानमदि वामना भवति वैष्णवाख्येष देव ददा समृद्धे त्वाष्टम् वटपमानभेद पशुगामस्पष्टा वै पशूनाम् मिथुनानाम् व्रजनहिता ष्टानमेव स्वेन भागधेनोपधावति स देवास्मै पशोन्मिसुनान् पदनयति प्रजाहि वादे तस्मिन् पशवः प्रविष्टा अशेषपुमान् सम्बडवः साक्षादेव प्रजान् पशोनवरुन्धे मैत्रज्ञश्वेन मालभेन सङ्ग्रामे संयत्ते समयकामो मित्रमेव स्वेन भागधेनोपधावति स देवैनम् मित्रेण सन्नगति विशालो भवति निजवसा जगत्येवैन राजापत्यम् कृष्णमालभेन वृष्टिगामः प्रजापतिर्वैनष्ट्यादेशे प्रजापतिमेव स्वेन भागधेनोपधापति स एवास्मै पर्जन्यम् वर्षयति कृष्णा भवत्ये तद्वै वृष्ट्यैरोपगौरूपेणैव वृष्टिमवरुन्धे शबलो भवति विद्युतमेवास्मै जनयत्वा वर्षगत्यवा शृङ्गो भवति वृष्टिमेवास्मै नियच्छति वरुणगो सुषपाणमन्नाद्यन्नोपानमत्सलेताम् वारुणे कृष्णाम् वशामवश्यत्तागस्वारे देवता आलभत ततो वैतमन्नाद्यमुपानमद्यमलमन्नाद्यादसन्तमन्नाद्यन्नोपनमेच्छलेताम् वारुणे कृष्णाम् वशामालभेद वरुणमेव स्वेन भागधेजेनोपधावति स एवास्मा अन्नम् प्रगच्छत्यन्नादेव भवति कृष्णा भवति वारुणेत्येषा देवतजा समृद्धे मैत्रग्श्वेतमानुभेद वारुणम् कृष्णममाञ्चौषधेनान् सन्धावन्न कामो मैत्रेर्वापोषधदो वारुणेरापोपाञ्च खलु वापोषधेनान् चलसमुपजेवामो मित्रावरुणावेव स्वेन भागभेदेनोपधावजितावेवास्मा अन्नम् प्रगच्छतोऽन्नादयेव भवत्यपाञ्चौषधेनाञ्च सन्धावान् भद उभयस्यावरुद्ध्यै विशाखो रूपो भवति देवते समृद्ध्ये मैत्रग्निश्वेतमालभेदवारुणम् कृष्णम् शोकामया वेगन्मैत्रो भवति मित्रेणैवास्मै वरुणगुम् शमयति यद्वारुणः साक्षादेवैनम् वरुणपाशान्मुञ्चत्युदयदेदा शुद्भवति जीवत्येव देवा वे पुष्टिन्नाविन्दन्ताम् मिथुने पश्यन्तस्यान्न समराधगन्तापश्वि ोर्वाजेठामैतस्याम् वदर्थमिति साश्विनोरेवा भवद्यः पुष्टिकामस्यात् सदेतामाहाश्विनीयमेम् वशामालभेदाश्विनावेव स्वेन भागधेनोपधापदितावेवास्मिन् पुष्टिम् धत्तः पुष्यति प्रजया पशुभिः
आश्विनम् धूम्रललाममालभेदयो दुर्ब्राह्मणः सोमम् पिपासेदश्विनौ वै देवानाम सोमपावास्तान्तौ पश्चा सोमपीठम् प्राप्नुतामश्विना वेदश्च देवता यो दुर्ब्राह्मणः सोमम् पिपासत्यश्विना वेवस्वेन भागधे जैनोपधावदिदावेवास्मे सोमपीठम् प्रगच्छद उपैनगुम् सोमपीठो नपतिजद्धूम्र भवति धूम्रिमाण ैवास्मादपहन्ति बलामो भवति मुखत एवास्मिन् तेजो दधाति वाजव्यङ्गो मृगमालभेदजमदग्भिवागुंसमभिषगुंसे जुडपूता वाभेदम् वा गृच्छदजमदग्भिवागुंसमभिषगुंसन्ति नैषग्राम्यः पशुर्नारण्यो यद्गो मृगो नैवैषग्रामे नारण्ये जमदग्भिवागुंसमभिषगुंसन्ति वाजुर्वै देवानाम् पवित्रम् वाजुमेव स्वेन धागते नोपधावति स देवैनम् पवयति पराजीवादे तस्मै यच्छन्ति यच्छति तमः पाप्मानम् प्रविशति यस्याश्विनेशस्य माने सूर्यो नाविर्भवति सौर्यम् बहुरूपमालभेतामुमेवादित्यज्ञस्वेन भागधेनोपधावति स देवास्मात् तमः पाप्मानमपहन्ति प्रतीच्यस्मै यच्छन्ति यच्छत्यपतमः पाप्मानगृह्णते इन्द्रम् वो विश्वधस्मरेन्द्रम् नरो मरुतो गर्धवो दिवो जावः शर्म धरेष्विन्द्रगम् सुहवगम् हवामहे गम् होमुचगम् सुकृतम् दैव्यञ्जनम् अग्निम् मित्रम् वरुणगम् सातजे भगम् जावा पृथिवे मरुतः स्वस्तजे मम त्वरः परिज्मावसर्हा मम त्व वातो अपाम् मृषन्वान् शिशीतमिन्द्रा पर्वता युवन्नस्तन्नो विश्वे परिवस्यन्तु देवा नाम हुवे दुराणाम् आयत्यपन्मरुतो वावशानाः श्रियसे कम्भानुभिः संमिमिक्षरे ते रश्मिभिस्तरक्वभिः सुखादयः एवाशीमन्तरिष्मिणो अभिरवो विद्रे प्रियस्य मारुतस्य धाम्नः अग्निः प्रथमो वसुभिर्न अव्यात् सोमो रुद्रेभिरभिरक्षदुत्मना इन्द्रो मरुद्भिरनतुधा कृणात्वादित्यैर्नो वरुणस्तगुं शिशातु सन्नो देवो वसुभिरग्निः सगुं सोमस्तनुभिरुद्रियाभिः समिन्द्रो मरुद्भिरजग्निः समादित्यैर्नो वरुणो अजिज्ञिवत् यथादित्या वसुभिः सम्बभोवर्मरुद्भिरुद्राः समजानताभिः देवा कृणामन्नहृणेदमाना विश्वे देवाः समनसो भवन्तु कुत्राचिद्यस्रसमृतौ रण्वा नरो नृषदने अर्हन्तश्चिद्यमिन्धते सञ्जनयन्ति जन्तवः सर्यदिशो वनामहे सगुं हव्यामानुषाणाम् उतर्जुन्नस्य शमसरितस्य रश्मिमाददे यज्ञो देवानाम् प्रत्येकसुम्नमादित्यासो भवता मृणयन्तः आवोर्वाचे सुमदर्वमृत्यादगुम्भश्चिद्यावरिवो वित्तरासत् शुचिरपः सूजवसा अदद्ध उपक्षेति वृद्धवया सुवीरः न चेष्टान्त्यन्त्यतो न दूराज्य आदित्यानाम् भवति प्रणेतौ धारयन्त आदित्या सोदयत्स्था देवा विश्वस्य भुवनस्य गोपाः दीर्घाधिजो रक्षमाणा स्वसूयमृदावानश्च जमाना ऋणानि तिस्रो भूमेः धारयन्त्रे गुरुतज्योन्त्रेण्य व्रताचे अन्तरेषादित्या महिवो महित्वम् तदर्जमन्वर्णमित्रचारु क्षत्रियागुम् अव आदित्यान् याचिषामहे सुमृकागुम् अभिष्टदे न दक्षिणाभिचिकितेन संज्ञान प्राचीनमादित्यानो तपश्चा आज्ञाचिद्वसवोधेर्याचिद्युष्मानीतो अभयम् ज्योतिरस्याम् आदित्यानामवसा नूतनेन सक्षेमहि शर्मणा सन्तमेन अनागास्त्वे अदितित्वे दुरासनिमै यज्ञम् दधतु श्रोषमाणाः इमम् मे वरुणश्रुधि हवमद्या च मृणजा त्वामवस्युराचके तद्वाजामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः
अहेणमानो वर्णेह बोधशकम् समान आयुः प्रमोषी ओ